भवति आपो वा अग्नेरायतनम् आयतनवान् भवति एवं वेद अपामायतनं वेद आयतनवान् भवति आयुर्वा अपामायतनम् आयतनवान् भवति वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद लोपामायतनं वेद आयतनवान् भवति मुष्यतपद आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपद आयतनम् आयतनवान् भवति एवं वेद लोपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेद लोपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद लोपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् लोपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद सुनावं प्रतिष्ठितां वेद तदेव तिष्ठति तद्विष्णोर्बलबाहुः यादेप्तिः किं पलायनम् एतो यद्धारयद्देवः तेजसे रोजसे बुभे याता विष्णोर्बलबाहुः अक्षरादीप्तिरुच्यते पदार्थारयद्देवः यद्विष्णोरेकमुत्तमम् आदित्ये चन्द्रवर्णानार्धमाधेहिरकुमारो यस्यग्नो सूर्यकलयाख्येयं एको रुद्रमुच्यते सहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो सन्धिः प्रचोदयात् पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदोत्पन्नाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्मः प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हिरण्यनाथाय विद्महे कीर्तनकृष्णाय धीमहि तन्नो नारसिंहः प्रचोदयात् भास्कराय विद्महे महद्युतिधराय धीमहि तन्नो आदित्यः प्रचोदयात् ईश्वराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् शरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्रः प्रचोदयात् आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् गोविन्दाय विद्महे गोपीजनवल्लभाय धीमहि तन्नो कृष्णः प्रचोदयात् वेदवेदाय विद्महे वेङ्कटेशाय धीमहि तन्नो श्रीनिवासः प्रचोदयात्
देव्यै च विद्महे विष्णुपत्यै च धीमहि लक्ष्मी प्रचोदयात् सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वगो हरतु मे पापं दूर्वा दुष्प्रणाशने काण्डात् प्रणोहन्ते परुषः परे देवानादूर्वे प्रदनु सहस्रेण शतेन च शतेन प्रतनोषि सहस्रेण विरोहसि तस्यास्य देवे शये विधेमः विशाभयम् अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसा धारयिष्यामि रक्षस्व मां पदे पदे राजाधिराजाय प्रसय्यसाहिने नमो वयं वै श्रवणाय कुर्महे कामाय मह्यं रामेश्वरो वै श्रवणो ददातु हेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्म ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोन्नमः तश्चरति भूतेषु गुहायां विश्वभूतेषु वैयज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वगो रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः तथा भावोज्योतिरसौवृतं ब्रह्मभूर्भुवस्सु वरो द्वैतं विष्णवे चरन्निर्भवति यज्ञो वै विष्णुः यज्ञ एवान्तरः प्रतिष्ठति श्रोत्रजुहोति विष्णवे स्वाहा यज्ञाय स्वाहा स्थायै स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् सत्यो जातं प्रपद्यामि सत्यो जाताय वै नमो नमः भवेनादिभवे भवस्वमा भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलप्रमदनाय नमः सर्वभूततमनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो यतो नितः शिवेतः सनः परुषदति दुर्गाणि विश्वानामेव सिन्धुम् दुरितान्त्यग्निः तपसात्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः त्वं पालयानव्यो अस्मान् भक्तिभिरति दुर्गाणि विश्वा पृथ्वे बहुलान पूर्वे भवातो गायतनयाय वन्दनावादुरितादिपर्षि अग्रे अत्रिवन्मनसा गृहाणो स्माकं बोध्यविदातनूनां सहमानमुग्रमग्नियो हवेम परमाः सदस्तादो सनः परुषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरिताग्निः नाशिकमेभ्यो अध्वरेषु सनास्योतानव्यस्य षष्ठी धर्मं विप्रयस्व अभ्यञ्जसो भगवाजयस्व दुष्टमयिदानि शक्तन्तवेन्द्रविष्णोरणसञ्चरेम नागस्य भूयागाद्यमन्वहौ पञ्चदशश्रीकामस्तदन्तवे आनन्दः कर्धवश्चैव निवेद इति विश्रुतायस्ते पुत्रा स्वयं श्रीदेवी देवता पद्मासने पद्मभूरो पद्माक्षी पद्मसम्भवे भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् स्वदाय च गोदायी धनदायी महाधने मे तु सदां देवीं सर्वकर सूर्याग्र सर्वाभां
सोमं पिबतु रुद्रः धनस्य स्वामिनो मह्यं साधु स्वामिने गोधोरजमात्सर्यं नरो भोनाशुभामतिः भवन्निकृतं ज्ञानां भक्तानां दिवो अप्रस्य विद्युतः अहं तु सर्ववेदान्यव ब्रह्मस्यो आत्मप्रिये वृत्तिरिवत्सहस्ते वत्पालये वत्पराय दाक्षी प्रिये विष्णुमनोनुकूले त्वत्पादपद्ममयि सन्निधत्वा वत्पासरस्था विपुलगणितटी वत्पवत्राय दाक्षी हेरावर्तनाभिस्तनभरणविदा शुभ्रवस्त्रोत्तरीया प्रिया लक्ष्मी नमोऽग्ने प्रसन्ना मम सर्वदा वहन्ति कमलासनस्था प्रतिभा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके त्र्यम्बके देवी नमस्ते धीमहि हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यवदे अम्बिकापतये उमापतये पशुपतये नमो नमः ॐ नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलं मोक्षरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः रुद्राय प्रसेदसे वेणुस्तमाय दव्यसे भोगे महन्तमगो हृदे रुद्रस्तस्मै रुद्राय नमोऽस्तु देवानां प्रथमं पुरस्तात् विश्वाधियो रुद्रो महर्षिः हिरण्यगर्भो पश्यत जायमानकोसनो देवः शुभया स्मृत्याः संयुनक्तो यस्मात् परन्ना परमस्ति किञ्चित् यस्मान्नानियो मध्याजोऽस्ति कस्तितो वृक्षैवस्तद्धो दिवि तिष्ठत्येकस्तेनेदौ पूर्णौ पुरुषेण सर्वम् प्रजया धरेण त्यागेन युगे अमृतत्वमानसो ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ते सर्वे ब्रह्मभावं परमे स्म भूतयत्पुण्डरेकं परमध्यचक्षुस्तं शोकस्तस्पल्यदन्तस्तदुपासितव्यो वेदादोस्सरः प्रोक्तो वेदान्तेज प्रतिष्ठितः यस्य प्रकृतिरेधस्य यः परस्य महेश्वरः महालक्ष्मी महाकाली महासुरी बालात्रोन्द्रे सदा राजराजेश्वरी देवताय नमः श्री उमापार्थलिंगेश्वर स्वामिताभ्यो नमः श्री सवितृसौर्यात्मनेच्छायां शाधवेदा श्री सवितृसूर्यादेवताभ्यो नमः श्री उग्रशाधे मंडपस्थापायतेभ्य सर्वाभ्यो देवताभ्यो नमः सुवर्णदिव्य मंत्रपुष्पं समर्पयामि प्रदक्षिणे ह्रीङ्कारत्रय संपुटे मनोपास्ते त्रये बहुलभर्वाक्यैरक्षतनुस्ततविधौ गोवाक्षमेताम्बिके सल्लामास्तुतयः प्रदक्षिणशत